हरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहन्तं सक्षुधं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीयः कृष्वेलदर्पात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः कृष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तम् त्वय्युत्ताम ग्रीष्मभीष्मोष्मतप्ता गोपाला व्यापिबन् क्ष्वेलतोयम् नश्यज्जीवान् विच्युतान् कश्मातले तान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासिथ द्राक् पीयूषाम्भोवर्षिभिः श्रीकटक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः स्वामालिङ्गं दृष्टनानाप्रभावा गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं श्येलवेगो मुकुन्दे क्युक्तो गोपैर्नन्दितो वन्दितो एवं भक्तान् मुक्तजीवान् विद्वं मुग्धापाङ्गैरस्तरोगान् स्तनोषि तादृग्भूतस्थितकारुण्यभूमा